परात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। ओम नमो भगवते तुभ्यं वटमूलनिवासिने पंचमांबिकम् प्रज्ञादायिने मायिने नमः। ओम नमो भगवते तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः। रुद्राय शम्भवे। अधचेत सर्वभावानां न विना तत्त्वमेककं समन्वयोऽस्ति तदिदं कथमैक्यं विभेदितम्। अस्य पूर्वस्मात् आहनिकात् संगतिः एवं क्रियते जी यत् एकतत्त्वम् अनङ्गीकृत्य लोकव्यवहारे सर्वे अनेकाः अनुभवतीः जी प्रसज्यन्ते। तान् एकैकं कृत्वा तासाम् अपह्नवं कृत्वा इदानीं सर्वत्र चराचरात्मके जगति परमैकत्वस्य समन्वयं संसाधयितुम् उपक्रमते। जी एतावता चतुर्थे तु ये एकतत्त्वम् अनङ्गीकृत्य या काचन विप्रतिपत्तयः यद्वा विसङ्गतयः उपतिष्ठन्ति तासां निराकरणम् एव तावत् मुख्यम् आसीत्। जी अस्मिन् आहनिके अथ चेत् सर्वभावानां न विना तत्त्वमेककं समन्वयोऽस्ति तदिदं कथम् ऐक्यं विभेदितम्। अत्र यदि एकतत्त्वं विना एकतत्त्वस्य अङ्गीकारं विना यदि समन्वयः न संभवति जी तो तत्तत्त्वं समन्वयोऽस्ति तदिदं कथम् ऐक्यं विभेदितं। तेन तु ऐक्यं न विभेदितम्। ऐक्ये तस्य ऐक्ये स एकतत्त्वं कथं भिन्नतां प्रापितः। एवम् एव परमं तत्त्वं नानारूपेण केन कारेण अनाविर्भूत तदपि भिन्नरूपतां प्राप्तमपि एकतत्त्वं स्वेन रूपेण अर्थात् एकरूपेण यह ब्रह्माण्डे सर्वदा कालानवच्छिन्नत्वेन अस्ति। परमशिवः स्वातन्त्र्येण आत्मानं नानारूपेण स्फुरयन्नपि स्वकीयं मौलिकं रूपम् एकतत्त्वात्मकं न जहाति। यथोक्तं प्रत्यभिज्ञानदे चितिः स्वतन्त्रा विश्वसृष्टि हेतुः। ये पूर्वं प्रथमैव आहनिके दैवे शिवशक्ति विभागः न स्वीक्रियते। यत्र शक्ति इति पदं निर्दिष्टं तत्र शिवस्यापि ग्रहणं भवति, यत्र शिवस्य ग्रहणं भवति तत्र शक्तेरपि ग्रहणं भवति इति प्रथमे आहनिके अनेन आनन्दपादेन प्रतिज्ञापितम्। तत्र चितिस्वतन्त्रा विश्वसिद्धिहेतुः सा स्वेच्छया स्वभित्तौ विश्वन्मुन्मीलयति। अस्य मंगलाचरणे अतीव चिन्मये स्वांगे स्वात्म विश्वालेख्य विधायिने इति भट्ट उत्पलाचार्येण मंगलाचरणे प्रथम एव प्रोक्तम्। स्वस्मिन् स्वात्मस्वभित्तौ करयति धरणी मा शिवान्तं जगद्या दृग्देवी मंत्रवीर्या शब्दराश्यन्तपूर्णा हन्तानन्तस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्तिः। स्पन्दकारिकायाः मंगलाचरणे अपि अनन्तस्फुरत्ता रूपिणी भगवती स्पन्दशक्तिः जयति इति यावतस्य विस्तरः स्यात्। यथा सर्वेषु भावेषु जदिजद्रूपेषु पदार्थेषु एकरूपता समता वर्तते तदर्थं तमेव विषयम् अवगमयितुं यः अस्मिन् आहनिके वर्ण्यते। यथा जातिचित् कदाचिदपि भेदावस्थानं पदार्थेषु परस्परं भिन्नत्वं नास्ति तथा तत् भिन्नत्वभाववत्वं श्रूयताम्। यादौ पुरा भिन्नभावाभावयोः भेदेषु अभेदम् अभेदे च भेदः परमेश्वरस्य भगवतः सामर्थ्यवशात् भवति इति पुरा प्रोक्तं चतुर्थे आहनिके। चतुर्थे तृतीये आहनिके
अत्र तमयि पुनः स्थूणानि खननन्यायेन पुनः स्थाप्यते। पूर्वं भूमिकाम् उपक्रम्य इदानीं विषयं प्रस्तौति चित्वादिति। सर्वे च ते पदार्थाः तेषां चित्वात् एकचिदात्मशक्तिरूपत्वात् विशेषः भेदः केन हेतुना अस्ति इति भवद्भिः शैवाद्वैतशास्त्रम् अमन्त्रद्भिः कथ्यताम्। यदि शैवाद्वैते भवतां श्रद्धा नास्ति तर्हि उच्यतां तदिदं कथम् ऐक्यं विभेदितं। भेदेष्वपि नानारूपेण भासमानेषु पदार्थेषु तस्य एकतत्त्वस्य व्याप्त्याः भेदेषु अपि एकता स्थिता सिद्धम् एकत्वं संसाधयति इच्छावन्त इति। यतो हि परमशिव इच्छाज्ञानक्रिया रूपशक्ति त्रिदय स्वभावः यतश्च सर्वपदार्थरूपेण स एव भगवान् स्फुरितोऽस्ति। येषां चतुर्वेद महाभागानां व्याख्या वर्तते। सुसूक्ष्म शक्तिकृतय सामरस्येन वर्तते चिद्रूपाह्लाद परमो निर्विभागः परस्तदा। ये पुरा प्रथमे आहनिके पुनः अस्य पुनरावृत्ति क्रियते। एवं सर्वेषु यथा सा शिवरूपता निरूपता निवृत्तिर्वा शक्तिकृतय योगिता संस्थितं नित्यं कथनीयं तथाग्रतः। इतः परं तस्य विस्तारः भविष्यति इति 49तमे श्लोके वर्तते। नारायण विभेदेष्वपि तद्व्याप्त्या भेदेष्वप्येकतया स्थिताः इच्छावन्तः सर्व एव व्यापकाश्च समन्ततः। विभेदेऽपि व्याप्तिः भवति एकतत्त्वस्य चिदात्मकस्य सद्वितीयरहितस्य परमेश्वरस्य विभेदेऽपि तस्य व्याप्तिः भेदेषु अपि एकता स्थिताः। विभेद भेदयोरपि कः अर्थः? विभेदेष्वपि तद्व्याप्त्या भेदेषु अपि एकता स्थिता इच्छावन्तः सर्व एव व्यापकाश्च समस्तकाः। समस्तक इच्छावन्तः समस्तापि सर्वे पदार्थाः इच्छावन्तः समस्ता एव समस्तकाः व्यापकाश्च समस्तकाः सर्वे तथा सर्वे सर्वे ज्ञानक्रियात्मकाः। यतो हि शिवस्य चिदेन अधिष्ठिताः व्याप्त्या सर्वेपि येषां संसर्गेण सर्वेपि ईदृशा एव जायन्ते। प्रभवश्च तथा सर्वे इच्छा मर्षस्तथा किलाः सर्वे स्वात्मपरिच्छेदवन्तो नित्यमवस्थिताः विकासाह्लादवन्तश्च सर्वे निर्वृत्तियोगिनः। सर्वेपि निर्वृत्तियोगिनः सर्वे अहं सर्वोपि निसर्गतः एव सर्वो जनाः सर्वानर्थ निवृत्ति परमानंद प्राप्तिं च इच्छति। इच्छति यदि इच्छा ज्ञान क्रिया और इत्यादि भी सर्वे भी सर्वेषु चिद्व्याप्त्या चिदात्मैक्य चित्यैक्य अधिष्ठितत्वात् सर्वेषु ज्ञानेच्छा क्रिया विमर्शादि स्वभाववन्तः सन्ति सर्वे जनाः। सर्वे केषाञ्चित् मते ये सर्वानर्थ निवृत्ति परमानंद प्राप्ति ही निसर्गतः भवति यस्य कृते गुरु सदन शास्त्राध्ययनं नानिवार्यम् इच्छाया कृते। अस्य वास्तविकी निवृत्तिः हेतु श्रवणादिभ्यः भवति। अत्र गुरुणा शक्तिपादादि अनुग्रहेण भवति। इच्छा स्वात्मपरिच्छेदवन्तः सर्वेपि जनाः निवृत्तयोगिनः विकासाह्लादवन्तश्च सर्वे निवृत्तियोगिनः भवन्ति निसर्गतः भवन्ति। आत्मप्रच्छादन क्रीडां कुर्वतो वा कथंचन माया रूपमिति इत्यादि खट्त्रिंशत् तत्त्वरूपताम्। ये पुनः अस्यैव एतेन परमेश्वरस्य जगत्स्वरूपत्वम् अग्रिमे प्रथमानिके यत् प्रोक्तं तस्यैवत्र प्रसंगवशात् पुनरावृत्तिः क्रियते। एवं भूतास्ते पदार्थाः नित्यं तिष्ठन्ति
अथवा परिच्छेदः ज्ञानं सर्वेपि आत्मज्ञानिनः विकासा हलादवन्तो निर्वृत्तियोगिनः इत्येताभ्यां परमशिवमयत्वं समेषां भावानां दर्शितम्। यत्र स्पष्टं नास्ति इमे निर्वृत्तियोगिनः एवं भवन्ति यदवा सर्वे जनाः निसर्गतः अनर्थनिवृत्तिं परमानन्दप्राप्तिं च इच्छन्ति। विकासाहलादवन्तो निर्वृत्तियोगिनः इत्येताभ्यां परमशिवमयत्वं सर्वेषां भावानां दर्शितम्। घटादीनां समस्तानाम् इच्छादेरल्पता अस्ति चेत् अन्यत्र देहे सर्पादौ दीपादौ नाग्निताल्पके स्वल्पतेजसि दार्ढ्याद्वा सर्वत्र शिवतुल्यता भवेदिच्छादिविषये सर्वत्र प्रविसारिणी। ननु घटादीनां जडतया ज्ञायमानानां पदार्थानाम् इच्छाज्ञानक्रियाम् अल्पत्वं परिदृश्यते चेत् न कापेक्षति। येषाम् इच्छाज्ञानक्रियत्वं वस्तुतः दृश्यते अस्माकं गौणवृत्त्या दृश्यते। गौणवृत्त्या दृश्यते यथा न कापेक्षति अन्यत्र देहे सर्पादौ तथात्वाभावात्। स्वल्पतेजसि क्षीणप्रकाशे अल्पके स्वल्पाकृतौ दीपादौ आदिना उल्मुखार्ची आदिग्राह्यम् अग्निदा अग्नेः सत्वं नास्ति अवश्यमेवास्ति इति काक्वाप् योजनीयम्। अत्र सोपहासम् अनेन प्रोक्तम्। अन्यत्र देहे सर्पादौ यद् बहुधा प्रोक्तं यत् घटादीनां समस्तानाम् इच्छादेरल्पता वर्तते। इच्छादेः ज्ञान इच्छा क्रिया इत्यादीनां स्वल्पं भवति चैतन्यान्नपेक्ष्य। स्वल्प तेजसि दार्ढ्याद्वा सर्वत्र शिवतुल्यता भवेदिच्छादि विषये सर्वत्र प्रविसारिणी। अस्य प्रत्युत्तरं दीयते सर्वत्र इच्छादि विषये इच्छा ज्ञान क्रियात्मके जगति सैव शिवतुल्यता प्रसृयमाणा अस्ति। यथोक्तम् ईश्वर प्रतिविज्ञायां तदेवं व्यवहारेऽपि प्रभुर्देहादिमाविशन् भान्तमेवान्तर अर्थौघम इच्छया भासयेत् बहिः। ಇದು ಸ್ಪಷ್ಟಂ अन्तः भान्तमेव बहिः भासयेत्। बहिः वो महायोगी व यः स्वेच्छया यदा अस्माभिः स्तूयते महायोगी यः स्वेच्छया बहिर्भासते तदेवं व्यवहारेऽपि प्रभुर्देहादिमाविशन् भान्तमेवान्तर अर्थौघम् इच्छया भासयेत् बहिः। भट्टनारायणेन प्रदक्षिणविश्रान्तत्रैलोक्यं कल्पनाशतैः कल्पयन्नपि कोऽयैकौ निर्विकल्पः प्रदक्षिणम् अविश्रान्तत्रैलोक्यं कल्पनाशतैः। तस्य अत्र कल्पना नाम संकल्प एव भविष्यति, न तु कल्पना यथा येषां भवति कल्पना बालादीनां कल्पना भवति मनोराज्ये तस्य तन्ना विपरीतं। कल्पनाशतैः कल्पयन्नपि कोऽपि एकौ निर्विकल्पो जयत्यजः। ಇದು ಸ್ಪಷ್ಟಂ ವರ್ತತೆ। दुःखादिना विशेषश्चेत् तत्राप्यविषयता न च दुःखे प्रविकासेन दुःखार्थे संगमात्। यदि दुःखादिना विशेषश्चेत् तत्राप्यविषयता दुःखादिषु शिवत्वं न भवति। दुःखादिषु यद् बौद्धानां मतं वर्तते सुखेन तदव्याप्तेः। अस्माकं मते सुखेन बौद्धानां मते सुखेन तदव्याप्ते दुःखानन्तरं सुखं सुखानन्तरं दुःखम् इति न भवति। दुःखम् एव शाश्वतं नित्यं च इति बौद्धानां प्रतिज्ञा वर्तते। तो अत्र तत्र शिवे असति अपि दुःखे दुःखादिना विशेषश्चेत् तत्राप्यशिवता न च तत्रापि शिवत्वं न भवति। दुःखेऽपि प्रविकासेन दुःखार्थे धृतिसंगमात्।
मधुसूदन सरस्वत्या दशश्लोक्याम् अस्य एवं क्रियते। दुखानि सन्तु नो शश्वत् तत्र तत्र जगद्गुरु कुन्ती वाक्यं भगवतः श्रीकृष्णस्य प्रति किम् अपुनर्भव दर्शनम् अपुनर्भव दर्शनं भगवतः श्रीकृष्णस्य दर्शनजन्यं सुखं भगवतः ये साधारण यद् दुःखम् आपतति उपपन्नं दुःखम् अन्तरितं भवति। अस्मिन् ये उदाहरणं दीयते मधुसूदनस्वामिना। न दुःखे तस्यैव इच्छा प्रसरात्। अनेन एवम् उक्तं दुःखेन संयुक्तो अर्थः दुःखार्थः दुःखमये विषये तत्रापि धृतिसङ्गमात्। धृतिः अत्र सर्वत्र धृतिः न भवति। धैर्यं स्थिरता सा च शिवस्य रूपं तस्याः सङ्गमः संसृष्टिः तेन दुःखार्थेषु बन्धनं मोह इत्युच्यते। अस्मादपि अस्माकं युक्तिः किं भवति भगवान्? अस्माभिः वेदान्तशास्त्रे युक्तिः दीयते आत्मा यदि भवेत् दुःखी कः साक्षी दुःखिता भवेत्। आत्मा यदि भवेत् दुःखी कः साक्षी दुःखिता भवेत्। यदि आत्मा दुःखी स्यात् तो दुःखस्य साक्षी कश्चित् भवितव्यः। अत्र अपरा एव युक्तिः दीयते कि दुःखेऽपि प्रविकासे दुःखार्थे धृतिसङ्गमात्। दुःखे धैर्यस्य सङ्गमः भवति। इदानीं जनाः दुःखी भवति तदानीं भगवान् शिवः धैर्यरूपेण तं दुःखं व्याप्नोति। इदानीं किं करोना दुःखं वर्तते, कथं करोनाजन्यं दुःखं वर्तते। तत्र सर्वे जनाः अत्र किं करोना इत्यस्य विध्वंसे अपि किं शिवस्य व्याप्तिः मन्तव्या, चिदैक्यं मन्तव्यं। कथम् एतद्द्वारा एतद्दृष्ट्या तु मन्तव्यमेव स्यात्। सुखेन तदनन्तरिते इति बौद्धानां प्रतिज्ञा। सुखेन तद्व्याप्ते येषां मते दुःखं नित्यं भवति, सुखं न भवति। यत् सुखानन्दं एतत्तु वैराग्य उद्दीपनाय। सौख्यं कुतः प्राणिनां विवेकन दुःखमपि सुखम् इति पातञ्जलानाम् अपि सूत्रे वर्तते। सुखमपि दुःखं विवेकिनां कृते सुखमपि दुःखं। तत्र अस्य येषां मते धैर्य इति व्याप्त्या दुःखेऽपि प्रविकासेन दुःखार्थे धृतिसङ्गमात् दृश्यते बन्धनं तेषु धृतिक्रीटादिके यथा निर्वृत्या यत्र योगोऽस्ति तत्रैव शिवता स्फुटम्। यद्वा धृति इति पदस्य कश्चित् भिन्नः अर्थः अभिप्रेतम्। धृतिः धारणं धीरता स्थिरता सा च शिवस्य रूपं तस्याः सङ्गमः संसृतिः तस्मात् तेषु दुःखार्थेषु बन्धनं मोहः दृश्यते यथा कीटादिके। अस्माकं युक्त्या तो सुष्ठुतरं निर्वाहः भवति। आत्मा यदि भवेत् दुःखी कः साक्षी दुःखिता भवेत्। दुःखस्य कश्चित् अहं दुःखी अहं सुखी इत्यादि सुख दुःखयोः कश्चित् साक्षी भवितव्यः। स एव चित्वैक्य रूपः चिदैक्यरूपः परमेश्वरः दुःखे सुखे च सुखस्य दुःखस्य च साक्षी वर्तते इति अनेन प्रयोजनं सिद्ध्यते। तेषां धैर्यप्रसङ्गः किं भवता रोचते न वा? धैर्यप्रसङ्गः इति किमपि तथा प्रकरणं नास्ति। कूकरसूकरकीटपतङ्गादिषु चाविधृतिः धीरता परिलक्ष्यते लक्ष्यते वा? एतेन इदम् अवसेयं यत्र दुःखादिकं परिस्फुटं यद्यत्र दुःखादिकं परिस्फुटं तत्र शिवत्वम् अपरिस्फुटं यत्र च निवृत्त्या मोक्षेण दुःखपरिहान्या योगः संश्लेषः अस्ति तत्र शिवत्वं सुस्फुटम् इति स्पष्टार्थः। अर्थात् यत्र सर्वानर्थनिवृत्तिः इति यत्र भवति यत्र भवितव्यं तत्र शिवत्वं शिवतत्वम् अपरिस्फुटं भवति। यत्र
परमानंद प्राप्ति तत्र शिवतत्त्वं सुस्फुटम्। अयमेव अर्थः निष्पादितं मनेन विदुषा। अथ चेत् चिद्वताम् एतद् वक्तुं युक्तं कदाचन पृथिव्यादेर्हि मूर्तस्य घटादेर्वा न युज्यते। नैवं घटस्य चैतन्यं मस्ति ज्ञानात् स्वकर्मणि नाज्ञात्वा कर्तुमिष्येत तथा चिदवबोधनात्। अथ चेत् चिद्वताम् एतद् वक्तुं युक्तं कदाचन भवतां चित् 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 चित्त्वैक्य चिद्वताम् ऐक्यपक्षे यदि चित् शक्ति चितिः वा ये चिद्वतामेव एतद् वक्तुं युक्तम् इति यदि भवताम् आक्षेपः स्यात् चेत् पूर्वपक्षी यदि एवम् आक्षेपेत कि एवं निर्वृत्या यत्र योगोऽसि तत्रैव शिवता स्फुटं धैर्यादीनां वा धैर्यादीनां धैर्यकीटादीनां लूता एकं काव्यं वर्तते आङ्ग्लकाव्यं जी किंग ब्रूस इत्यस्य। जी एकः कश्चित् फिरङ्गेषु राजा आसीत् ब्रूस इति नामधेयः। ब्रूस इति नामधेयः राजा आसीत्। जी शत्रुभ्यः पराजिता बहुवारं विजिगीषति बहुवारं च पराजिता खेदखिन्नः स क्वचित् विजने गतः। तत्र तेन एका लूता दृष्टा। सा च लूता आरुरुक्षति पुनः स्खलिता भूमौ निपतति पुनः आरुरुक्षति आरुहति अर्धमार्गे किञ्चित् आरुह्य पुनः भूमौ निपतति एवं स पुनः बहुवारं करोति। एक आङ्ग्लकाव्यं वर्तते। तो लूता कीटादौ अपि धैर्यम् अस्ति इति सोमानन्दपादेन शोभनम् उक्तम्। कथम्? जी अथ चेत् चिद्वताम् एतद् वक्तुं युक्तं कदाचन चिद्वतामेव यथा लूतादिप्रसङ्गे तस्य कस्य राजा विशेषस्य प्रसङ्गे एवं तत्तु चिद्वतामेव एतद् वक्तुं युक्तं पृथिव्यादैर्हि मूर्तस्य घटादैर्वा न युज्यते। यदि धृति इत्यादि रूपेण शिवत्व व्याप्तिः शिवस्य सद्भावः कीटादिषु एव तावद् भवति। अन्ये तु अन्येषु जडेषु घटादिषु न तु धीरा न तु अधीराः। कथम ये रामसराई महाभागा विसन्ति किम्? एषा एभ्यः सर्वेभ्यः म्यूट् कृतम् एवं किमपि वक्तुं प्रतिवक्तुं शक्नुवन्ति। अहं सन्नद्धः स्वयं स्वयंपदः। मैं सूयते। अच्छा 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 ह्यस्तनं किमपि विघ्नायितम् आसीत्। एवमेव धृति इति रूपेण केवलं चिद्वतामेव तावत् प्रसङ्गः इति स्यात् चेत् घटादिषु नास्ति जडेषु मूर्ति पृथ्व्यादि नैवं घटस्य चैतन्यम् अस्ति ज्ञानात् स्वकर्मणि नाज्ञात्वा कर्तुमिष्येत यथा चिदवबोधनात्। येषां मते चिदैकात्म्य मते घटादिषु अपि चैतन्यं भवति। शिवस्य सत्त्वास्वीकारो न युक्त इति चेत् मैवम् अत्र अनुमानमाह घटस्य चैतन्यम् अस्ति स्वकर्मणि ज्ञानात्। घटः स्वकर्मणां विषये ज्ञानवान् अस्ति। जलाहरणक्रियादिषु क्रियां निष्पादयति न तु गृहनिर्माणादिकां क्रिया। अत्र तर्कसङ्गतिं प्रदर्शयति नाज्ञात्मीति नाज्ञात्वा कर्तुमिष्येत यथा चिदवबोधनात्। अत्र तर्कसङ्गतिः प्रदर्शि नाज्ञात्वा। अत्र अस्मिन् प्रसङ्गे यदि कश्चित् चित्शक्ति चेतनारूपा जडशक्तिर्जडात्मिका तत्र सर्व चित्शक्तिरेव जडत्वं तस्यैव जडत्वेन व्यापकत्वात् सा एव चित्शक्ति जडेषु जडशक्तिरूपेण व्याप्नोति और चैतन्येषु चित्शक्तिरूपेण चैतन्यान् चित्शक्तिरूपेण व्याप्नोति। तदैव तस्य घटादिषु अपि एकान्ततः जडत्वं नास्ति। जडत्वं नाम येषां मते भवति एव न। प्रकाश ज्ञानजननात् जनेः कर्ताः जडः कथं जडेन व्यज्यते नापि चैतन्यम् अजडात्मकम्।
चिदात्मैव हि देवो अन्तः, ये अस्माकं यथा बौद्धादिषु भवति और अस्माकम् अजातवादे दृष्टिवादे एवमेव भवति। जी चैतन्यमेव स्पन्दमानः चक्षुरादिरूपेण घटपटाद्याकारेण स्फुरति। वस्तुतः घटादीनां सत्ता इहापि न मन्यते। मन्यते अत्र च मन्यते खलु श्रीचरणः? घटादीनां सत्ता पृथक् मन्यते। अत्र शैवदर्शने इदानीं यथा शैवदर्शने घटादीनां जडत्वं न मन्यते। घटः जानाति, शिवः घटं जानाति, घटः शिवं जानाति इत्यादि आकारकः प्रमा अत्र स्वीक्रियते। नो चेत् घटाद्यवच्छिन्ने स्थाने चित्वैक्यं तत्र तस्य तत्र व्यभिचारः स्यात्। चित्वैक्यस्य घटादिषु यदि जडत्वं इमे स्वीकुर्यात् असौ स्वीकुर्यात् तर्हि घटादि अवच्छिन्ने देशे तावत् प्रान्ते चितैक्यं न स्यात्। नहीं, तथा विभेदः नास्ति इति खलु आगतं। सर्वं शिवात्मकम् इति कृत्वा घटादीनामपि शिवरूपत्वमेव इति आगतं। शिवरूपत्वम् अतैव चैतन्यात्मकत्वम्। एवञ्च तेषां स्वरूपतः अपि सत्त्वमस्ति इति पूर्व आह्निकेषु आगतम्। अच्छा, घटरूपेणापि सत्यमेव इति पूर्वम् आगतम्। सतीश महोदय, जी घटो जानाति इति व्यवहारः न भवति लोके। अत्र अस्ति इति उच्यते। अत्र पश्यन्तु, कथं यथा अनुमानं पश्यतु। घटः स्वकर्मणां विषये ज्ञानवान् अस्ति, जानाति, घटस्य चैतन्यमस्ति, स्वकर्मणि ज्ञानात्। विमतं घटः स्वकर्मणां विषये ज्ञानवान् अस्ति, विमतं प्रतिज्ञा। एतस्मादेव कारणात् स जलाहरणादिकां क्रियां निष्पादयति। जलादि न तु गृहनिर्माणादिकां क्रियां। जलाहरणादिक्रियायाः निष्पत्त्या घटः ज्ञानवान् अस्ति। तत्र हेतुः अपि च न अज्ञात्वा इत्यपि च ज्ञानाभावे सति किमपि कर्तुम् इच्छा न जायते। यथा विद्युज्जनिकां क्रियाम् अजानन् भगवान् यदा वैष्णवेषु प्रसिद्धं वर्तते, वैष्णवेषु प्रसिद्धं वर्तते, जले विष्णु, स्थले विष्णु, विष्णु पर्वतमस्तके, ज्वालामालकुले विष्णु, सर्वं विष्णुमयं जगत्। विष्णुः प्रश्नः श्रीचरण, विष्णुमयत्वं शिवमयत्वे नास्ति। नहीं, अत्र बहुभेदः नास्ति, सादृश्यं तु अस्ति एव तावत्। केचन जडेषु घटादिषु चैतन्यं नास्ति, लोके एवं विध व्यवहारः प्रसिद्धम्। अहं घटं जानामि, घटः मां न जानाति इत्येव सर्वत्र। एवम्, अतएव प्रश्नः इदानीम्, अतएव प्रश्नः उदेति, अस्य संगति कथं स्यादिति। घटः जानाति इति कथं निर्णेतुं शक्येत? अत्र अनेन ये ज्ञानवान् अस्ति, घटः स्वकर्मणां विषये ज्ञानवान् अस्ति, एतस्मादेव कारणात् सा नाम घटः जलाहरणादिकं क्रियां निष्पादयति। एवं नास्ति। अयं तर्कः अस्माकं मते घटेः चैतन्येन अधिष्ठितत्वात् घटः चैतन्येन अधिष्ठितः घटः ज्ञानवान् भवति, वस्तुगत्या नहीं। अत्र प्रमाणं किं स्वामिपादः? तत्र तो लोके शास्त्रान्तरे एवमेव भवति, जडत्वात् घट परप्रकाश्यत्वात् जडत्वात् घटादिवत्। कथम् एवं परप्रकाश्यत्वं वर्तते, यथा जडत्वं तु तत्र वक्तुं शक्येत, किन्तु ज्ञानवान् घटः ज्ञानवान् इति साधयितुं यदनुमानमुच्यते तत्र जलाहरणादिषु घटस्य कर्तृत्वं बाधितमेव, तस्य साधनत्वम् अपेक्षते। एवं साधनत्वं मात्रं वर्तते, कर्तृत्वं नास्ति।
येषामपि शोभनं प्रतिपद्यते। एवं घटाहरणादिषु घटस्वात्मनैव घटः जलं न आनयति। कश्चित् जनाः कश्चित् प्रयोज्य वृद्धः घटादिषु जलं संभृत्य आनयति। एवं एभ्यः एतस्मादेव कारणात् सा जलाहरणादिकां क्रियां निष्पादयति, न तु गृहनिर्माणादिकां क्रियां। यतोहि घटस्य ज्ञाप्तिमात्रे परमेश्वरेण अधिष्ठितत्वात् घटः अपि ज्ञानवान्, ज्ञानवान् अस्ति। तर्हि एव घटः केवलं जलाहरणम् आदिक्रियां सम्पादयति, न तु गृहनिर्माणादिकां क्रियां सम्पादयति। तत्र हेतुः दीयते। अस्मिन् दृष्टान्तः विषमः वर्तते, विषमः दृष्टान्तः। अस्माकं मते यदि वृत्तिं नावलोक्यतां, केवलं मूलमात्रम् अवलोक्य घटस्य चैतन्यम् अस्ति, नैवं घटस्य चैतन्यम् अस्ति ज्ञानात् स्वकर्मणि। घटादीनां स्वकर्मणि ज्ञानात् चैतन्यम् अस्ति, चैतन्येन अधिष्ठितत्वम् अस्ति इति अस्य संगतः अर्थः। नाज्ञात्वा कर्तुमिष्येत यथा चिदवबोधनात्। तस्य कर्तुमिष्येत नाज्ञात्वा कर्तुमिष्येत तथा चिदवबोधनात्। येषां मतेऽपि ज्ञानजन्या भवेत् इच्छा, इच्छाजन्या क्रिया। ज्ञानेच्छा क्रिया, क्रिया ज्ञान इच्छा इत्यादि यथा स्यात् तथा नैवं घटस्य नैवं पूर्वपक्षं व्यावर्तनं क्रियते। पूर्वपक्षं व्यावृत्य घटस्य चैतन्यम् अस्ति इति स्वमतं स्थापयति। चैतन्यम् अस्ति ज्ञानात् स्वकर्मणि ज्ञानात्। तत्र स्वकर्मणि ज्ञानात् न अज्ञात्वा कर्तुमिष्येत। यदि जडः घटः अज्ञातज्ञकूटौ घटः स्यात् चेत् तस्य कर्तृत्वं न संभवति। कर्तृत्वं नाम जलाहरणादिकर्तृत्वं न भवति। तथा चिदवबोधनात् तस्य कर्तुमिष्येत इच्छा, ज्ञानेच्छा, क्रिया इति सर्वत्र सर्वं व्याप्नोति। तो एकैकं कृत्वा कर्तुमिष्येत इच्छा वर्तते, क्रिया वर्तते, चिदवबोधनात् ज्ञानम् अपि वर्तते। तो अत्र ज्ञानम् अनेन ज्ञाने हेतुः केवलं जलाहरणादिक्रियां यतोहि जनाः विविच्य जनाः विवेकवन्तः एव एवं कुर्वन्ति, इदं मम कार्यं वयं नास्ति। तो तद्वत् घटः चिदात्मकः सन् जलाहरणादिकां क्रियां निष्पादयति, न तु गृहनिर्माणादिकां। कथम्? तत्र बहु व्यभिचार अतिव्याप्तिः वर्तते। वाद्ययन्त्रादौ यद् घटं तत्र घटानां घटस्य किं तेन वाद्यत्वेन ध्वनिः निष्पाद्यते, तत्र अतिव्याप्तिः वर्तते। तत्र घटः चैतन्यः सन् जलम् एव मे आहर्तव्यं, न तु किं तालादिषु प्रसज्जितव्यम् इति घटः विवेचितुं न शक्नोति। अत्र तर्कसङ्गतिं प्रदर्शयति नाज्ञात्वा इति। ज्ञानाभावे सति कमपि कर्तुम् इच्छा न जायते, किमपि कर्तुम् इच्छा न जायते। यथा विद्युज्जनिकां क्रियामजानन् पशुपालादौ विद्युज्जनिकां क्रियामजानन् पांशुलपादौ हालिको न विद्युज्जननाय स्पृहयति। विद्युज्जनं नाम ये आकाशे यत् विद्युत् तडिदित्यर्थः। पांशुलपादादयः अपि आडयति अभ्रम् इति तडित्।
ताडयति अभ्रमिति तडित् बिजली इति बिजली इति पदवाच्यं। विद्युत् विद्युत् विद्युज्जनिकां क्रियां न जानाति पशुपालः पांशुलपादः हालिकाः प्राकृताः जनाः बिजली कथम् उत्पाद्यते विद्युत् तां क्रियां न जानाति। स तस्य अज्ञानेनैव विद्युत् जननाय न स्पृहयति। ये तडित् तडित् कथम् उत्पद्यते तद्वयमपि कुर्मः, विद्युत् इत्यस्य जननाय यत्नं कुर्मः इति हालिकादीनामपि प्रवृत्तिः न दृश्यते, यतोहि तत्र ज्ञानं नास्ति। एवमेव अनेनैव तर्केण अनेन एवं स्थापितं यत् घटस्य चैतन्यरहितः घटः नास्ति इति अग्रे वक्ष्यते। एकत्र चित्शक्तिः चेतनारूपा, जडशक्तिः जडात्मिका। एकवारम् अवलोकनं क्रियते अस्माभिः। ललिता सहस्रनाम कस्यचित् पार्श्वे वर्तते। एक कथमः कस्मिन् वर्तते, कस्मिन् शतके वर्तते चित्शक्तिः चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृति संध्या द्विजवृन्दनिषेविता द्विजवृन्दनिषेविता द्वितीये शतके श्रीमणि सद्भ्रीं चित्शक्ति चेतना रूपा जड़शक्ति जड़ात्मिका गायत्री व्याहृति संध्या। चित शक्ति चेतना रूपा। कथम श्लोकः? 140 शताधिक 140तमः। मध्यमा वैखरी रूपा 140 शताधिक 140तमः। 140 ही औपम्य शक्ति चित शक्ति ही औपम्य शक्ति ही चिदित्युपमायाम् इति यास्कस्मृतेः। चिदिति चोपमार्थे प्रयुज्यमान इति पाणिनि स्मरणात्। द्वये अक्षरे ब्रह्मपरे अनन्ते विद्या विद्ये निहिते यत्र गूढे क्षरं त्वविद्या यमृतं त्वविद्या विद्या विद्ये ईशते यस्तु सोऽन्यः इति श्वेताश्वतरनिर्दिष्टं विद्यापदेन उच्यते। चित् अविद्यानिवारकत्वरूपं सामर्थ्यं चैतन्या परपर्यायं वा चित्शक्तिः। देवी भागवते पंचमस्कन्धे वर्तते सर्वभूतेषु शक्तिः सर्वात्मना नृप। सर्वभूतेषु नाम घटस्यापि अंतर्भाव, घटेपि अंतर्भाव। घटे वर्तते सर्वभूतेषु शक्तिः सर्वात्मना नृप। सर्वात्मना शक्तिहीनस्तु प्राणी भवति सर्वदा। चित्शक्तिः सर्वभूतेषु आद्याकारेण चित्शक्तिः परमेश्वरस्य विमला चैतन्यमेव उच्यते इति संक्षेपशारीरकाचार्यः। तदेवाह चेतना रूपा चित्शक्ति परमेश्वरस्य विमला चैतन्यं वेव उच्यते इति संक्षेपशारीरका। चैतन्य रूपा शक्तिः इति गौडपाद सूत्रञ्च।
देवी भागवते प्राथमिकश्लोकेऽपि सर्वचैतन्यरूपां तामाद्यां विद्यां च धीमहि बुद्धिं यानः चोदयात्। इयं चित्रिचरणा गायत्री। तो अच्छा, चित शक्ति जाता। अब जड़ शक्ति जड़ात्मिका अत्र जड़म दृश्यमात्रमात्मा स्वरूपम यस्या मायायाः सा जड़ात्मिका। तत्र यथा चिशक्ति रूपेण सर्वान् भूतान् व्याप्नोति अधितिष्ठति तद्वत् जड़ शक्त्यात्मिकापि सा एवमेव। चतुर्विंशत्यक्षरा छंदो गायत्री गायत्री छंद कर्मदेवी यद्वा गायत्र्या गोपकन्या जड़ शक्तिर्जड़ात्मिका। सृष्टव्य जगदात्मक शक्ति शक्त्य प्रतियोगिको माया परिणाम विशेषो जड़ शक्ति। सृष्टव्य जगदात्मक शक्त्य प्रतियोगिको माया परिणाम विशेषो जड़ शक्ति। सृज्य शक्ति मात्रोपलक्षणम एतत्। उक्तंज विष्णु पुराणे शक्तयः सर्वभावानाम् अचिन्त्य ज्ञान गोचरा शतशो ब्रह्मणस्तास्तु सर्गाद्या भावशक्तयः भवन्ति तपसां श्रेष्ठ पावकस्य यथोष्णता निमित्तमात्रमेवासो सृज्यानां सर्गकर्मणि प्रधानकारिणी भूता यतो वै सृज्य शक्तयः निमित्तमात्रं मुक्त्वैव नान्यत् किञ्चिदपेक्षते नीयते तपसां श्रेष्ठ स्वशक्त्या वस्तुतस्तुतां जडं दृश्यमात्रमात्मा स्वरूपम यस्याः मायायाः सा जडात्मिका। दृश्यमात्रं जडं अत्र दृश्यमात्रं जडत्वे दृश्यत्वम् इति उक्तम्। यस्याः मायायाः सा जडात्मिका। अत्र जडत्वं दृश्यत्वम् इति प्रोक्तम्। जडत्वे हेतुः दृश्यत्वम्। किन्तु अत्र मायायाः सा तद्रूपं सा जडात्मिका मायायाः भवति स्वरूपम् इत्युच्यते। तो चिदाधिष्ठानत्वात् नो चेत् चितः शक्तिर्नास्ति इति आयाति खलु। जडशक्तिः उभयोः यद् एका एव भगवती व्याप्यान् जड़ चित्शक्त्या सर्वान् भावान् व्याप्नोति चित्शक्तिरूपेण सा एव जड़शक्ति इति अनेन मृत्पाषाणादीनां जड़त्व हेतु। जड़त्व हेतु अपि तर्हि एव भवति यदि चिदाधिष्ठितत्वं। दृश्यं जड़मात्रमात्मा स्वरूपं यस्या मात्राया एनम् अस्य मते जडात्मिका इत्यत्र आत्मशब्दः स्वरूपपरः जडस्वरूपा अस्याः मायायाः इत्यर्थः। मायायाः जडस्वरूपत्वं। माया जड़ स्वतः किन्तु सन्निधानेन मायायां सत्ता स्फूर्तिश्च समायाति। यथा मायायां समायाति तथैव मायायाः कार्येषु अपि समायाति। एवमपि भगवतः एवं शिवस्य व्याप्त्या चिद्रूपस्य शिवस्य व्याप्त्या घटादिषु अपि चैतन्यस्पर्शः वर्तते। न्यूनातिरेकं तु प्रथमे श्लोके मीमांसितम् अनेन। क्वचित् न्यूनं वह्न्यादौ क्वचित् न्यूनं भवति प्रकाशकत्वं, क्वचित् बहुज्वाज्वल्यमानासु अधिकं भवति। अच्छा, ये शिवदृष्टिं अनुसर्यताम्। अथेदं भवता वक्तव्यं यद् घटादेः अचैतन्यं भवता कथं केन प्रकारेण आज्ञातं। ननु घटादो चेष्टोन्मेषादि अभावात् चैतन्यभाव इति चेत् न। चैतन्यं नवम कक्षायां भवति भगवान्। इदानीं मया नवम कक्षायाम् अधीतम् इति मया इदानीमपि स्मर्यते। जी।
नवम कक्षायां जड़ और चैतन्ययोर कः भेदः इति विशंसितम्। तत्र भवति गतिः, श्वसनं, प्रजननम और प्रतिक्रिया चतुर्षु। आंग्लभाषायां मया नवम कक्षायाम् आंग्लभाषायाम् अधीतम्। लोकोमोशन और किं भवति रेस्पिरेशन, अपरः रिप्रोडक्शन रिस्पान्स् टु स्टिम्युलै। बायोलॉजी इत्यस्मिन् चतुर्भिः चिज्जडयोः भेदः ज्ञायते। किन्तु अस्य मते अनेन ये घटादेः यदि अचैतन्यं भवतां मते तत् अचैतन्यं कथं भवति? घटादेर्भवता ज्ञातम् अचैतन्यम् अचैतन्यं कथं यदि चेष्टोन्मेषादिभावत्तन् मूर्छिते किं करिष्यति? यदि चेष्टा नास्ति, न चेष्टते, उन्मेषः न भवति, आदित्यनेन अन्यतपि यत्किमपि चैतन्यादौ उपलभ्यन्ते, तेषाम् अभावे यदि चैतन्यं भवता न स्वीक्रियते, जडत्वमेव तावत् स्वीक्रियते, तर्हि मुग्ध एक मूर्छा एक अधिकरणं वर्तते मुग्धादि अर्धसम्पत्ति। जी मूर्छिते किं करिष्यति? चेष्टोन्मेषादभावात् तन्मूर्छिते किं करिष्यति? जडत्वं मन्स्यते भवता। ये अर्धसम्पत्ति के वो अधिकरणं किमस्ति? सूत्रं मुग्धे अर्धसम्पत्तिः परिशेषात्। परिशेषात् मुग्धे अर्धसम्पत्ति। अत्र येषाम् अभावे वृक्षादिषु अपि जडत्वमेव येषां मते। यदि येषां प्राणान् उन्मेष विहारादि चेष्टोन्मेषादि अभावात् जडत्वम् आशङ्क्यते घटादीनां, तत्र वृक्षादिषु अपि अतिव्याप्तिः मन्यते, अतिव्याप्तिर्भविष्यति। न च घटादौ प्राणादुन्मेषविरह अभावः तत्र जडत्वं स्वीक्रियत इति वाच्यं। कस्य पुरुषस्य तत् प्राणादिकस्य अभावत्वं सर्वचैतन्यवादे तु चार्वाको अत्र न सिद्ध्यति। प्राणाद्युन्मेषविरहात् अभिव्यक्तं नु कस्य तत् सर्वचैतन्यवादे तु चार्वाको अत्र न सिद्ध्यति। तो एक अस्य अपरं प्रयोजनं भवति यदि घटस्य प्राणादि सत्ता प्राणस्य क्वचित् एवं विवादः प्रसक्तः। मूर्धादो न तस्य प्रतिमा अस्ति यस्य नाम ये किं अथर्ववेदे महाद्यशः यस्य नाम मध्यशः। तो चेत् येषां मते केचन अत्र एकदेशिनः सन्ति, तेषां मते मूर्ते शालग्राम विग्रहादौ शिवलिंगादौ चैतन्यं नास्ति। अतः बाह्येषु प्रतीकेषु और किं नाम मूर्त्यादिषु अर्चना न विधेया, तद्वेद विरुद्धम् अस्ति। तत्र एका युक्तिः दीयते प्राणस्य सर्वव्यापकत्वं। चेष्टोन्मेषाद्यभावात् चैतन्याभावः इति चेत् चेष्टादि उन्मेषाभावात् न च घटादो द्वितीया युक्ति। चेष्टा उन्मेषाद्यभावात् तन्मूर्छिते किं करिष्यति, और प्राणादि उन्मेष विरहात् अभिव्यक्तं नु कस्य तत् सर्वचैतन्यवादे तु चार्वाको अत्र न सिद्ध्यति। ये पंचमहाभूतानां जडत्वम् इच्छन्ति तेपि गुरुवः आं भगवन् तत्र प्रति उपसर्गपूर्वक मांग धातोः सदृशार्थकः वर्तते। प्रतिमा इत्यस्य प्रतिपूर्वकं मानार्थं धातुः माने तो मांग माने तस्य न तस्य सदृशः अस्ति इत्यर्थः। सादृश्यं तु अत्र नास्ति। अस्य अर्थः मन्त्रे तु अस्य अर्थः नास्ति, न तस्य प्रतिमा अस्ति। तत्र मीङ् माने धातुः वर्तते। मांग माने प्रति उपसर्गपूर्वकः मांग माने धातोः मांग माने
प्रतिना तस्य सादृश्यार्थकः गृह्यते अत्र किं? राजू राजू तस्य जी गुरुजी। परिच्छेद्यत्वं नास्ति, तस्य परिच्छेद्यत्वं नास्ति, तस्य व्यापकत्वात् परिच्छेद्यत्वं नास्ति, तात्पर्यमस्ति। नास्ति। एवम् एवम् यदि प्राणात्मकः सूत्रात्मा प्राणात्मकः वर्तते सर्वव्यापकः स आब्रह्मस्तम्भपर्यन्तान् व्यष्टिशरीरे लिङ्गशरीराभिमानी मन्यते, सूक्ष्मशरीरं व्याप्नोति और समष्टि तत्र सूत्रात्मतया आब्रह्मस्तम्भपर्यन्तं सर्वं प्राणेन अधिष्ठितं वर्तते। तद् श्रुतयः सन्ति अप्सु प्राणाः प्रतिष्ठिताः एवं मृत्पाषाणादौ अपि प्राणात्मकत्वेन सूत्रात्मा वर्तमानः। तो सा एव प्रतिमा ईश्वरस्य यद्यपि प्रतिमानं नास्ति, ईश्वरस्य प्रतिमानं नास्ति, यदि ईश्वरः जगत्कर्तुः ईश्वरः तस्य सृष्ट्यादि अवच्छिन्ने कस्मिन् देशे काले यद्वा वस्तुनि वा ईश्वरस्य यथावत् व्याप्तिः न शक्यते। ईश्वरः स्वकार्य ईश्वरः व्यतिरेकी। एवं यद्यपि तस्य मानः प्रतिमा यद्वा तस्य सादृश्यं क्वचित् नास्ति, तथापि प्रतिमादौ नास्ति इति न वक्तव्यम्। कथं? सत्यं। प्रतिमादौ तस्य व्यापकत्वं वर्तते। द्वितीया युक्तिः जडादीनां चैतन्ये जडत्वनिरासे न च घटादौ प्राणाद्युन्मेषस्य विरहः अभावः। अत्र वैदिकी प्रक्रिया अपि सुसंगता। प्राणशक्तिः सर्वं व्याप्नोति। प्राणः सूत्रात्मा वेदांत प्रक्रियासु सतीशा महाभागाः जी प्राणः सूत्रात्मा आब्रह्मस्तंभ पर्यन्तान् सर्वं व्याप्नोति जी एवं मन्यते। एवम् एवं मृत्पाषाणादीन् अपि व्याप्नोति। जी येषु अपि अप्सु प्राणाः प्रतिष्ठिताः। एवं भङ्ग्या जलादीनां विग्रहणं भवति, पृथ्व्यादीनां विग्रहणं भवति। जी एवं घटे भी प्राणशक्तिः वर्तते। कथम्? एवं वायुना खलु सूत्रेण इदं वोचं भूतं च प्रोतं च। केन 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 सूत्रेण? वायुना खलु गौतमसूत्रेण अच्छा अच्छा। भूतं च प्रोतं च इति। प्रोतं च प्रोतं च। वायुना खलु, वायु नाम तो प्राणस्य उपलक्षणम्। एवं तो न च घटादौ प्राणादुन्मेषस्य विरहः अभावः, तस्मात् तत्र जडत्वं स्वीक्रियत इति वाच्यम्। यद् प्राणादुन्मेषविरहात् घटादीनां जडत्वम् इति स्यात् चेत् अग्रे किञ्चित् उपरि इति स्यात् चेत् कस्य विरहः? कस्य पुरुषस्य स्वीकार इति वाच्यं। कस्य कस्य विरहः? पुरुषस्य अभावत्वं अभिव्यक्तं परिस्फुटं न कस्यापि इत्यर्थः। न कस्यापि इत्यर्थः। यथा जगति सर्वेऽपि पदार्थाः पञ्चीकृताः तेन घटादिष्वपि वायोः सत्त्वात् वायोरेव च प्राणादित्वात् घटादावपि प्राणादे सत्त्वं सुसिद्धम् इति। एवञ्च संसारेऽस्मिन् सर्वेऽपि पदार्थाः भवता चेतना वा स्वीकर्तव्याः स्युः अचेतना वा। अच्छा, अनेन एवं जडत्वनिरासेन चार्वाका अपास्ता। जी अचेतना वा सर्वचैतन्यवादे तो भवनमित्रस्य चार्वाकस्य सिद्धान्तः खण्डितो भविष्यति। भवनमित्रः नाम ये घटादौ जडत्वम् इच्छन्ति। यदि च भवता सर्वैः एकैकोऽपि परमाणुश्चेतनाः स्वीक्रियते तर्हि एकस्यामेव घटव्यक्तौ अनेके चेतना आपतेयुः इति वैशेषिकस्य परमाणुवाद एव निरस्तः स्यात्। तदैवाह परमाणुकथा नहि इति। परमाणुकथा नहि इति तस्मादेवं मन्तव्यं यत् शिवतत्त्वस्य परमेश्वरस्य तथा
तेन प्रदृश्यमान प्रकारेण सम्भूते उत्पत्तेः प्राकट्यात् सर्वं समञ्जसम् अथवा तथा भवता तेन तेन रूपेण शिवतत्त्वस्य सम्भूतिर्न मन्यते तर्हि इदमेव मन्तव्यं यद् एकैकश एव चैतन्यम् अस्ति सर्वत्र एव अस्ति इत्यर्थः। एकैकश चैतन्यम् अस्ति सर्वत्र एव अस्ति इत्यर्थः। अस्य अर्थः कथम् अनुसन्धेयम्? एकैकश चैतन्यम् अस्ति सर्वत्र चास्ति इति वा? एवं उभयथापि एकैकशः अपि पदार्थानां चैतन्यं भवति तथा च सर्वत्रैव अस्ति इत्यर्थः आयाति। स्थूलदेहां पुंसां मतिर्यत्र जडत्वम् उपलक्षयति तत्रापि परमार्थतश्चैतन्यम् अस्त्येव इत्याशयिनाः अनभिव्यक्तस्वरूपम् अत्र 21 तथा वा शिवतत्त्वस्य सम्भूते अथवा तथा एकैकशो चैतन्यम् अनभिव्यक्तरूपकम् इतश्च तेऽपि चिद्वन्तः स्वात्मनि ज्ञानयोगतः स्वयमेव न चेत् ज्ञानम् आत्मन्येषां प्रजायते। घटादीनां चैतन्ये हेत्वन्तरं प्रस्थापयति इतश्च। देवदत्तादिना तेषां बोधः कथं क्रियते तदेवाः स्वयमेव न स्वकमेव स्फारयति नान्यथा। यदि देवदत्ता घटे चक्षुः प्रेरयेत् नयति तर्हि किं करोति? नयनेन तस्य चक्षुर्गोलकं घटपर्यन्तं न प्रयाति प्रत्यक्षदृष्टत्वात्। ननु शक्तेः अव्यतिरेकात् सर्वत्र सत्त्वात् शक्तिमतो देवदत्तस्य भोगतायां भोगसम्पादनविषये तत्रैव देवदत्तशरीर एव वेदनं घटादिर्ज्ञानं जायत इति चेत् न। आत्मनः परममहत्परिमाणवत्वेन यत्र यत्रात्मसत्ता तत्र सर्वत्र ज्ञानोत्पत्तौ शरीरस्य व्यर्थत्वापत्तेः। न च शरीरोऽयं जडत्वात् चैतन्याभाववत् शक्तः शक्तिस्वरूपचैतन्यम् अपेक्ष्यत इति वाच्यम्। घटस्यापि तत्शक्त्याः एव अपेक्षते तत्रापि चैतन्यस्य अवश्यमेव स्वीकारात् तस्मात् घटादौ अपि चैतन्यं मूलीकर्तव्यम् इत्याशयः। ये तान्त्रिकानां सिद्धान्तः वर्तते। नान्यथा ग्रहणं तेषां देवदत्तेन चेत् भवेत्। देवदत्तोऽत्र किं कुर्यात्? चक्षुश्चेत् प्रेरयेत् घटे गोलकं न प्रयाति यः शक्तेरव्यतिरेकतः शक्तिमद्भोगतायां तत्रैव वेदनम्। आत्मनः व्यापकत्वेन शरीरे व्यर्थता भवेत्। जडत्वात् अथवा शक्तः तच्छक्त्या तद्घटो भवेत्। 25 पर्यन्तं घटादीनां जडत्वं निरस्य चैतन्यात्मकत्वम् अनेन साधितं। 25 श्लोकपर्यन्तं। पुरा शक्तेरानयने चक्षुः शक्तं न वेति वा तस्यापि शक्तेः कल्प्यत्वे भवत्यानन्त्यसङ्गमः। येषाम् अनवस्था दोषः आयाति। यदि ज्ञेयता शक्तिः स्वाभाविकी नास्ति किन्तु चक्षुषा तत्राधीयत इति चेत् तर्हि वक्तव्यं यत् तत्शक्त्याधान सामर्थ्यं चक्षुषि स्वाभाविकं परेणाहितं। स्वाभाविकं चेत् घटे एव किं न मन्यते भवता सा स्वाभाविकी शक्तिः। परेणाहितं चेत् भवत्यानन्त्यसङ्गम अनवस्थापातः। भवतां मते वृत्ति अंतकरणात् वृत्तिः अंतःकरणात् घटादि संस्कृता वृत्ति चक्षुरादि मार्गेण बहिर्निर्गत्य व्याप्यान् घटादीन् व्याप्नोति। तेषाम् अज्ञानाकारम् आवरणं भङ्क्त्वा घटे ऐक्यं विभजुषि सौरालोकादिवत् झटिति संकोच तत्रयं प्रयोगः सिद्धांत बिंदौ एवं तत्र अयं प्रयोगः वेदांत सिद्धांते वेदांत प्रक्रियासु घटे चेत न मन्यते सा स्वाभाविकी शक्ति परेणाहितं चेत भवत्या अनन्त्य परेण अस्माकं सिद्धांते परेण आहिता मंतव्या यद्वा स्वतः घटस्य एव शक्ति।
नहीं, स्वतः घटस्य शक्तिर्नास्ति। नास्ति अस्माकं मते। मनसो न च बाह्ये तस्यापि प्रसरः क्वचित्। प्राक्शक्तिरसामर्थ्य शक्तेः शक्तत्वमापतेत् शक्तिर्घटेत्र किं कुर्यात् गृहीत्वान्तरथा विषेत्। बुधनोदरादिकं तत्तु गृहीत्वा न च विद्यते। अत्र पृथुबुधनोकार खरपद्वय संयोगः घटः इति। अच्छा, यदि शक्तिः मनसः शक्ति इति मन्तव्यः। अच्छा, इदं मनसः प्रेरकत्वम् अनेन न मन्यते किम्? पुरा एकवारं प्रेरकत्वं खण्डितम्, आत्मनः प्रेरकत्वं। सा एव चित्शक्तिः मनादि उपहिता यदि चक्षुरादिद्वारेण बहिर्गत्वा घटेन ऐक्यं भवति, यस्मिन् का बाधा? यदि मनसः मन्तव्यः तर्हि न एव वैशेषिकसिद्धान्तानुसारेण शरीरस्य मनसा प्रसारः न भवति। एवं शरीरस्य बहिः मनसः स्वतन्त्रः प्रसारः न भवति श्रीचरण। अच्छा, एवं परतन्त्रं बहिर्मनः इति न्यायात् तस्य मनसः क्वचिदपि बाह्ये बहिःप्रदेशे प्रसरः गमनं नास्ति तस्य अणुत्वात्। अच्छा, अत्र हेतुः भवता हेतुः किम् आसीत्? सूत्रं किम् अस्ति? किं किं भवता एकं सूत्रम् अत्र प्रोक्तं, परतन्त्रं बहिर्मनः। परतन्त्रं बहिर्मनः। जी, तो स्वातन्त्र्येण मनसा बहिर्गतिर्न भवति, न भवति बाह्यविषयेषु। अस्य नास्ति। अनेन बहिर्गमनः बहिर्गमनाभावे हेतुः अणुत्वम् इति प्रोक्तम्। अच्छा, तस्य अणुत्वात् तेन घटपटादीनां ज्ञानं अणुत्वं कथं हेतुः? अणुत्वेव जडत्वं हेतुः इत्येव जडत्वं वक्तव्यम्। अतः ज्ञानसम्भविष्यात्। चेतनप्रेरितत्वे सति गच्छति न गच्छति इति चेतनस्यैव कारणतः वक्तव्या स्यात्। तात्विकानां मते यदा विष्णोः परिणामित्वं मन्यते, तात्विकानां मते अपि घटादीनां चैतन्यत्वं स्वीक्रियते न वा? तद आकारगुणत्वात् न द्रव्याच्च चलनं पृथक् शक्तिर्न चापि तज्ज्ञानं येन सा तन्निवेदयेत्। शक्तिमतो भिन्नत्वात् एकस्य गुणः रूपत्वात् अपरस्य च आश्रयत्वात् मनसा इवं शक्तिः मन्येत् यदि तर्हि यक्षा तत्राक्षेपद्वयं नये वैशेषिक नये मनसा बहिर्गतिः नास्ति और वेदांतादि शास्त्रम् अनुसृत्य तस्य मध्यमपरिमाणतया बाह्यप्रसरः स्वीक्रियते तर्हि शक्तिः अत्र घटविषये किं कुर्यात्? मध्यपरिमाणतया तो मनः स्वतः मनसः बहिःप्रसरः न भवति। तत्तत् उपहिता मन अंतःकरण उपहितायाः वृत्तिः बहिःप्रसरः भवति वेदान्तशास्त्रे। यद्वा वेदान्तादिशास्त्रमध्ये श्रीवैष्णवानां विशिष्टाद्वैतिनां काचित् पृथक् प्रक्रिया भविष्यति। अत्र घटविषये किं कुर्यात् इति प्रश्नः उत्तरं ददाति। गृहीत्वाति मनः घटादिकम् उपसृत्य घटव्यक्तिं गृहीत्वा आदाय अन्तरतः शरीराभ्यन्तरम् आविशेत प्रविशेत इत्यापत्तिः। वेदान्तनये यथा जलं तडागोदरस्थं ततो निर्गत्य कुल्यात्मना केदारादिकं प्राप्य केदारादि आकारेण परिणमते तथैव मनसोपीन्द्रियप्रणालिकया शरीरात् बहिर्निर्गत्य येषां मन इत्यस्य काचित् मनसा अन्तःकरण उभयता वृत्ति नामैभ्यः क्वापि न उल्लिख्यते। बहिर्निर्गत्य विषयप्रदेशं प्राप्य विषयाकारेण परिणमते।
तदसिद्धान्ते च तत्तु मनस्तु बुधनोदरादिकं बुधनं च तदुदरं तदादिर्यस्य स बुधनोदरादिकः शेषात् विभाषा इति क्वप् क्वप् कप् वा कप् कप् प्रत्यय तब तं घटादिकं गृहीत्वा शरीराभ्यन्तरं निविशेत् यतो हि मनसोः घटादिभ्यः पृथग्भूय चलनादिकम् असम्भवति न सम्भवी तदेवाह न द्रव्यात् चेति किन्तु घटज्ञानं तु प्रविशति न वा यतो हि मनसः घटादिभ्यः पृथग्भूय चलनादिकम् असम्भवे न सम्भवेत् घटं घटं घटस्य चालनं कः इच्छति घटज्ञानस्य ग्रहणं भवति तदेवाह न द्रव्यात् चेति शक्तेः पार्श्वे तथा भूतं ज्ञानमपि नास्ति एभ्यः सोमानन्दपादेन या काचन युक्तयः अत्र प्रस्तुताः जी ताभ्योऽपि निपुणतरा युक्तिः वेदान्तादिशास्त्रे सन्ति एवं एतदेव एनमेव अर्थं साधितुं शोभनायुक्तिः दुःखस्यापि तत्र कः साक्षी दुःखिता भवेत् तत्र चित्वैक्यम् अपि साध्यते सर्वत्र शिवत्वम् अपि साध्यते दुःखस्य दुःखेपि शिवत्वं साध्यते ननु घटाभ्यन्तरे वर्तमाना शक्तिरेव शरीराभ्यन्तरं प्रविशति इति चेत् न शक्त्या सह शक्त्याश्रयस्य घटस्यापि प्रवेशस्य आवश्यकत्वात् यावत् च न घटस्य प्रवेशे शरीरे प्रवेशः तावदणुप्रमाणेन मनसा घटस्य असम्भवात् सम्बन्धात् घटज्ञानस्य अनुपत्तेः अतः घटेः शक्तिस्वीकृति असङ्गता कस्य वेदान्तिमतं एतत् घटस्यान्तरे वर्तमाना शक्तिरेव शरीराभ्यन्तरं प्रविशति इति शक्त्या सह शक्त्याश्रयस्य घटस्यापि प्रवेशस्य आवश्यकत्वात् यावच्च न घटस्य शरीरे प्रवेशः तावदनुप्रमाणेन मनसा घटस्य असम्बन्धात् घटज्ञानस्य अनुपत्तेः अतः घटे शक्तिस्वीकृति असङ्गता एवं घटे शक्तिस्वीकृतिरसङ्गता किन्तु यदि अस्मिन् अणुप्रमाणत्वं स्वीकृतमिति कृत्वा अस्मिन् मतं तु नास्ति वेदान्तनये मनसः अणुप्रमाणत्वं भवति इति अनेन प्रोक्तं पूर्वं मध्यमपरिमाणत्वं स्वीक्रियते मध्यपरिमाण अच्छा मध्यपरिमाण तस्य अणुत्वात् अणुपरमा न्यायवैशेषिकमते न्यायवैशेषिकमते अणुप्रमाण अणु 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 अणुत्वं स्वीक्रियते विभुत्वेन्द्रियाणां ते किं वृथैव शरीरता चक्षुषा चेदर्पितं मे मनसा आत्मन्यथार्पते अथ आत्मनि यथार्प्यते ननु घटाभ्यन्तरे वर्तमाना शक्तिरेव शरीराभ्यन्तरं प्रविशति इति चेत् न शक्त्या चेत् यदिन्द्रियाणां विभुत्वेन परिमाणवत्वेन घटादिज्ञानानां सिद्धिरमन्यते तर्हि किं ते तव मते शरीरता शरीरस्य सत्त्वं वृथैव व्यर्थम् उरीकरिष्यते न इत्यर्थः ननु चक्षुषा विषयम् आदाय मनसि समर्प्यते मनश्च तमात्मनि समर्पयति इति सरण्या आत्मनो घटादेर् अपरोक्षानुभूतिर्भवति इति चेत् तर्हि भवताम् आप्तवचः शैव सिद्धान्तः स्फुटम् यदि चक्षुषा विषयम् आदाय मनसि समर्प्यते मनश्च तमात्मने समर्पयति तर्हि तो मया प्रोक्तं मनसा घटसञ्चालनं कथं भविष्यति आत्मनो घटादेरपरोक्षानुभूतिर्भवति इति चेत् तर्हि भवताम् आप्तवचः सिद्धान्तः स्फुटं मनसि आयातं स्वीकृतं भवतामत्सिद्धान्तितम् इत्याशया अस्माभिः सदैव आत्मनो ज्ञानेच्छाक्रियावत् स्वीकारात् शक्तिर्ज्ञानस्य हेतुत्वस्वीकारे ये विकल्पाः समुत्थिताः मनसो ज्ञानस्य हेतुत्वस्वीकारे त एवापतन्ति अतः सर्वे पदार्थाः इच्छाज्ञानक्रियावन्तः स्वीकर्तव्याः इच्छादिकं च परमशिवस्य स्वातन्त्र्यम्
शादिकं चक्षुरश्मि गमत्वं चेत् सप्रत्यक्षोर्करश्मिवत् भावानां प्रतिबिम्बत्वम् आत्मनोऽपि न युक्तता। प्रतिबिम्बेषु असत्यत्वात् अमूर्तेषु येषु अगोचरात् तस्मात् घटः स्वमात्मानं अवगच्छन् अवस्थितः। तस्मात् घटः स्वमात्मानम् अवगच्छन् अवस्थितः। एतावता अग्रे श्वः भविष्यति। घटादीनां चिदात्मकत्वं यावत् साधितं वर्तते। अत्र उदाहरणम् अपि अस्माकं मोघं गतः। दृश्यत्वात् घटादिवत् तत्र दृश्यत्वम् अपि घटादीनां जडत्वे हेतुः नास्ति। यथा विष्णुः ये एका मया श्लोकः प्रोक्तं, जले विष्णु, स्थले विष्णु, विष्णु पर्वतमस्तके, ज्वालामालकुले विष्णु, सर्वं विष्णुमयं जगत्। विष्णुश्च चिदात्मकः, तेन चिदात्मना विष्णुना अधिष्ठितत्वात् जड़ादिषु शालग्रामशिलादिषु चरणोदकेषु और आहितासु अग्न्यादिषु प्राणेषु प्राणात्मकेषु शब्द ब्रह्मणि सर्वत्र चैतन्यमेव चैतन्यं भाव्यते। तो घटस्य अपि घटे चैतन्ये का हानि? घटे चैतन्ये हानिर्सु नास्ति, किन्तु उक्तासु युक्तिषु एभ्यः घटस्य चिदात्मकत्वं साधितव्यं साधने या युक्तयः दीयन्ते तासु काचित् विप्रतिपत्तिः। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं वेदितविविधभूषं दक्षिणामूर्तिमीडे। ओम नमो भगवते तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजाङ्गमानमेवाद्वयं तस्मै श्रीगुरुमूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं मायाकल्पितदेशकालकलना वैचित्र्यचित्मायावी वज्रंभयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितां साक्षात्करणात् भवेत् पुनरावृत्तिरभवां बहुविधौ। तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। नानाचित्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य च चक्षुराधिकरणद्वारा बहिस्फुरते ज्ञानामीतमेव भान्तमनुभाति तत्समस्तं जगत्। तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। देहं प्राणमिन्द्रियाण्यचलं स्त्रीबालान्तजनोपमास्त्वमिति भ्रान्ताः महाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। राहुग्रस्त दिवाकरेन्दु सदृशो मायासमाच्छादनात् सन्मात्रः रागस्वासमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बाल्यादिषु तथा सर्वास्तवस्वर्धमानमहमित्यन्तः स्वात्मानं प्रकटीकरोति भजता यो मुद्रया भद्रया। तस्मै श्रीगुरुमूर्तये नमः श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणदया स्वामी संबन्धतः शिष्याचार्यतया तथैव
स्वप्ने स्वप्ने जाग्रदिवाय येष पुरुषो मया परिभ्रामितः तस्मै श्रीगुरुमूर्तये वैदं श्रीदक्षिणामूर्तये। भूरम्भांस्यनिलो निलो परमहरनाथो हिमांशुकुमादित्याभातिचरा यस्यैव मूर्तिष्टकम् नान्यत् किञ्चन नान्यतकिञ्चन विद्यते विमृशतां यस्मात् यस्मात् परस्मात् विभोः। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिदं सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादनुस्मिंस्तवे येनानुस्मृतवे तेनास्य श्रवणात् श्रवणात् तदर्थमननात् ध्यानात् च तदर्थमननात् सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं या ईश्वरत्वं सतसिद्धे तत्पुनरष्टधा पुनस्तदा परिणतम् ऐश्वर्यमव्याहतम् पटविटपि पटविटपसमीपे समीपे भूमिभागे भूभागे षण्णं सकलमुनिजनानां सकलमुनिजनानां जानदातारं ज्ञानदातारमारात् त्रिभुवनभूमीशं त्रिभुवनदक्षिणामूर्तिः दक्षिणामूर्तिमीडं जननमरणदुःखच्छेदं जननमरणदुःखच्छेददक्षं नमामि। अंगुष्ठतर्जनीयोगमुद्राव्याजेन देहिनां श्रुत्यर्थं ब्रह्मजीवैक्यं दर्शयन्नोवताच्छिवः। नारायण ओम। रामसुलाई महाभागा ये विषय रुचते न वा? जी स्वामी पद बहु कल्याणं भवति रोचते। इदानीं समीचीनं स्वामी पद। अहम् अतीव समीचीनं सौख्यं वर्तते। जी स्वामी पद बहु सौख्यं भवति, वृत्तेश्च ऐस्थल्यमपि भवति। एवं। हाँ जी स्वामी पद। चरणेषु कोटिशः प्रणामाः स्वामी पद। नमो नारायण नारायण श्री चरणेषु ओम। प्रणाम। नारायण। प्रणाम।